ओम श्रौत्रारहन्ति जणैर्गुण्यैर्महर्षिभिर्हृदिवन्तो स्तूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते तुदादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे अष्टमः पाठः गतपाठः प्रवृत्तः। अस्य अष्टमस्य पाठस्य आरम्भे तावत् धिधारणे इति धातुं वयं पठितवन्तः, अस्य रूपाणि उक्तवन्तः। ततः क्षि निवासगत्योः षु प्रेरणे कृविक्षेपे किरतौ इति इमान् धातून् पठितवन्तः। कृविक्षेपे इति धातोः सन्दर्भे किरतौ लवने इति तत्र सूत्रम् अपि अस्माभिः पठितम्। अस्य अर्थः दृष्टः। उपात् किरतः सुडागमः स्यात् छेदेऽर्थे उपस्किरति इति उदाहरणं साधितं। ततः अडभ्यासव्यवायेऽपि सुटकात् पूर्व इति वक्तव्यम् इति वार्तिकं पठितम्। उपास्किरत् उपचस्कार इति रूपद्वयं पठितम्। ततः हिंसायां प्रतेष्ठे सूत्रं पठितम्। उपात् प्रतेष्ठ किरतेः सुट् स्यात् हिंसायाम् इति तस्य अर्थः दृष्टः। उपस्किरति प्रतिस्किरति इति रूपद्वयं तत्र च साधितं। ततः गृनिगरणे इति धातुः अस्माभिः पठितः। अत्र अचिविभाषा इति विशेषः दृष्टः। गिरतेः रेफस्य लुत्वं स्यात् अजादौ इति सूत्रस्य अर्थः दृष्टः। गिरति गिरति इति जगार जगार जगरिथ जगलिथ गरिता गरिता इत्यादीनि रूपाणि पुरस्कृत्य सर्वाण्यपि रूपाणि अस्माभिः विशेषसहितानि उक्तानि। ततः द्रङ् आदरे धृङ् अवस्थाने इति धातुद्वयं पठितं। ततः परस्मैपदिनः धातवः पठ्यमानाः वर्तन्ते। तत्र प्रच्छज्ञीप्सायां सृजविसर्गे टुमस्जो शुद्धौ इति एते धातवः पठिताः। टुमस्जो अर्थात् मस्ज इति धातुसन्दर्भे वार्तिकम् एकं पठितं। मस्जेः अन्त्यात् पूर्वं वाच्यः इति उक्तम्। ततः रुजोभङ्गे भुजो कौटिल्ये क्षुपस्पर्शे ऋषरिषहिंसायाम् इत्येते च अन्ये अपि धातवः तत्र अस्माभिः पठिताः। गतपाठस्य अन्ते तत्र व्याख्यायाः पङ्क्तयः इत्थमासन्। ममङ्थेति मस्जेर्द्वित्वे हरादिशेषे ममस्जुत्थ इति स्थिते स्कोः संयोगाद्योरन्ते चिरिसकारलोपे ममजुत्थ इति स्थिते जस्य कुत्वेन गकारे मस्जिनशोर्झलिति नुमि तस्यानुस्वारे तस्य परसवर्णो ङकारः कस्य चर्त्वेन क इति बोध्यम्। यद्यपि अकारात् परत्र नुमि सत्यपि इदं सिद्ध्यति तथापि अन्त्यात् पूर्वो नुमित्यस्य मग्नित्यादौ न लोपः फलम्। अन्यथा उपधात्वाभावान् नस्य लोपो न स्यादिति भावः। एवं ममङ्क्तेति मङ्क्षितीत्यत्र तु सस्यषत्वं विशेषः। रुजोभङ्गे इत्यारभ्य विच्छगतौ इत्यतः प्रागनिटः इति एतावत्पर्यन्तश्च व्याख्याभागः अस्माभिः गते पाठे तत्र पठितः। अयम् अष्टमः पाठः अभूत्। अधुना तावत् अस्माकं क्रमे तुदादिप्रकरणस्यास्य नवमः पाठः आरब्धो भवति। अस्मिन् नवमे पाठे वयम् अग्रिमं धातुं पश्यामः। मूले तावत् लिशगतौ इति धातुः दृश्यते। अस्य रूपाणि वदामः। लिटि लिशति लिशतः लिशन्ति लिशसि लिशथः लिशथ लिशामि लिशावः लिशामः इमानि रूपाणि भवन्ति। ततः लिटि लिलेश लिलिशतुः लिलिषुः लिलशिथ लिलिशथुः लिलिश लिलेश लिलिशिव लिलिशिम इति इमानि च रूपाणि तत्र
लिट् लकारे भवन्ति। ततः लोट् लकारः भवति, तस्य लेष्टा लेष्टारौ लेष्टारः लेष्टासि लेष्टास्थः लेष्टास्था लेष्टास्मि लेष्टास्वः लेष्टास्मः लृटि लेक्ष्यति लेक्ष्यतः लेक्ष्यन्ति लेक्ष्यसि लेक्ष्यथः लेक्ष्यथा लेक्ष्यामि लेक्ष्यावः लेक्ष्यामः लोटि लिशतु लिशतात् लिशतां लिशन्तु लिश लिशतात् लिशतं लिशत लिशानि लिशाव लिशाम लङि अलिशत् अलिशताम् अलिशन् अलिशः अलिशतम् अलिशत अलिशम् अलिशाव अलिशाम विधिलिङि लिशेत् लिशेतां लिशेयुः लिशेः लिशेतं लिशेत लिशेयं लिशेव लिशेम आशीलिङि लिश्यात् लिश्यास्तां लिश्यासुः लिश्याः लिश्यास्तं लिश्यास्त लिश्यासं लिश्यास्व लिश्यास्म लुङि अलिक्षत् अलिक्षताम् अलिक्षन् अलिक्षः अलिक्षतम् अलिक्षता अलिक्षम् अलिक्षाव अलिक्षाम लृङि अलेक्षत् अलेक्षताम् अलेक्ष्यन् अलेक्ष्यः अलेक्ष्यतम् अलेक्ष्यत अलेक्ष्यम् अलेक्ष्याव अलेक्ष्याम सम्यक्। ततः मूले अपि अलिक्षत् इति लुङः एकमेव रूपं दत्तमस्ति। अग्रिमं धातुम् अधुना पठामः। अग्रे धातुः भवति स्पृशसंस्पर्शने इत्यस्ति। तत्र लटि स्पृशति स्पृशतः स्पृशन्ति स्पृशसि स्पृशथः स्पृशतः स्पृशामि स्पृशावः स्पृशामः लिटि पस्पर्श पस्पृशतुः पस्पृशुः पस्पर्शितः पस्पृशथुः पस्पृशा पस्पर्श पस्पृशिव पस्पृशिम इति इमानि रूपाणि भवन्ति। लुटि मूले स्पृष्टा स्पर्ष्टा इति रूपद्वयं दत्तमस्ति। व्याख्याता कथयति अनुदात्तस्य चर्दुपथस्यान्यतरस्यामिति अम्बिकल्पमत्वा आह स्पृष्टा स्पर्ष्टा इति अम्बिकल्पपूर्वकतया रूपद्वयमत्र भवति। अमः पक्षे रूपं भवति स्पृष्टा रूपाणि भवन्ति स्पृष्टा स्पृष्टारो स्पृष्टारः स्पृष्टासि स्पृष्टास्थः स्पृष्टास्थः स्पृष्टास्मि स्पृष्टास्वः स्पृष्टास्मः अमभावपक्षे ऋकारस्य गुणः भवति। अतः स्पृष्टा स्पृष्टारो स्पृष्टारः स्पृष्टासि स्पृष्टास्थः स्पृष्टास्था स्पृष्टास्मि स्पृष्टास्वः स्पृष्टास्मः समीचीनं। लृट् लकारे अपि अमागमविकल्पेन रूपाणि भवन्ति। अमः पक्षे स्पृक्षति स्पृक्षतः मूले दत्तमस्ति स्पृक्षति स्पृक्षतः स्पृक्षन्ति स्पृक्षसि स्पृक्षथः स्पृक्षतः स्पृक्ष्यामि स्पृक्ष्यावः स्पृक्ष्यामः अमागमाभावपक्षे स्पर्क्ष्यति स्पर्क्षतः स्पर्क्ष्यन्ति स्पर्क्ष्यसि स्पर्क्षथः स्पर्क्षथ स्पर्क्ष्यामि स्पर्क्ष्यावः स्पर्क्ष्यामः ततः लुङि नैव मूले लुङः दत्तमस्ति परन्तु वयं तु क्रमेण गच्छामः। अग्रे लोटलकारः भवति तस्य रूपाणि वदामः स्पृशतु स्पृशतात् स्पृशतां स्पृशन्तु स्पृश स्पृशतात् स्पृशतं स्पृशत स्पृशानि स्पृशाव स्पृशाम लङि अस्पृशत् अस्पृशताम् अस्पृशन् अस्पृशः अस्पृशतम् अस्पृशता अस्पृशम् अस्पृशाव अस्पृशाम विधिलिङि स्पृशेत् स्पृशेतां स्पृशेयुः स्पृशेः स्पृशेतं स्पृशेत स्पृशेयं स्पृशेव स्पृशेम आशीलिङि आशीलिङि स्पृश्यात् स्पृश्यास्तां स्पृश्यासुः स्पृश्याः स्पृश्यास्तं स्पृश्यास्त स्पृश्यासं स्पृश्यास्व स्पृश्यास्म इति इमानि रूपाणि भवन्ति। सम्यक्। लुङि तत्र अमः पक्षे अस्प्राक्षीत् इति मूले दत्तमस्ति खलु तत्र तदेव स्पृश मृष कृश त्रिषध्रुवाञ्चरे सिज्वा वक्तव्यः सिजः पक्षे रूपं भवति अस्पार्क्षीत् इति अमः पक्षे तु अस्प्राक्षीत् सिजपि अम् अपि अतः अस्प्राक्षीत् अस्प्राष्टाम्
अस्प्राक्षुः एवं खलु अस्प्राक्षी कथम् अस्प्राक्षीत् इति खलु वृद्धिरपि भवेदेव खलु अस्तु तर्हि अस्प्राक्षीत् अस्प्राष्टाम् अस्प्राक्षुः अस्प्राक्षिः अस्प्राष्टम् अस्प्राष्ट अस्प्राक्षम् अस्प्राक्ष्व अस्प्राक्ष्म पक्षे अस्पार्क्षीत् अस्पार्ष्टाम् अस्पार्क्षुः अस्पार्क्षीः अस्पार्ष्टम् अस्पार्ष्ट अस्पार्क्षम् अस्पार्क्ष्व अस्पार्क्ष्म इति एवं रूपाणि क्षपक्षे तु सिजविकल्पः भवति क्षपक्षे तु अस्पृक्षत् अस्पृक्षताम् अस्पृक्षन् अस्पृक्षः अस्पृक्षतम् अस्पृक्षत अस्पृक्षम् अस्पृक्षाव अस्पृक्षाम लृङि ततः लृङि रमः पक्षे नैव अमः पक्षे अस्पृक्षत् अस्पृक्षताम् अस्पृक्षन् अस्पृक्षः अस्पृक्षतम् अस्पृक्षत अस्पृक्ष्यम् अस्पृक्ष्यावः अस्पृक्ष्यामः अमभावपक्षे अस्पर्क्षत् अस्पर्क्षताम् अस्पर्क्षन् अस्पर्क्षः अस्पर्क्षतम् अस्पर्क्षत अस्पर्क्ष्यम् अस्पर्क्ष्याव अस्पर्क्ष्यामः इति इमानि भवन्ति रूपाणि सम्यक् ततः अग्रे व्याख्यात्र किमुच्यते किमपि न अग्रिमः धातुः गृह्यते तेन मूले लुङः तदेव त्रीणि रूपाणि उक्तानि सन्ति एव अस्माभिः सर्वाणि उक्तानि एव अस्प्राक्षीत् अस्पार्क्षीत् अस्पृक्षतस्तु अग्रे धातुः पठनीयः वर्तते विच्छ गतौ सम्यक् अत्र पठितां व्यवस्थां स्मारयन्नस्ति मूले गुपूधूपिति आयः गुपूधूप विच्छि पणिभ्य आयः विच्छि विच्छधातुः प्रसङ्गः तु नागतः अतः स्मर्तव्यम् एवं खलु आर्धधातुके वा नाम आर्धधातुके परतः अयम् आयादेशः विकल्पेन भवति इति तत्रैव अस्माभिः पठितमासीत् अतः लटः रूपं कथयति मूले विच्छायति विच्छायति विच्छायतः विच्छायन्ति विच्छायसि विच्छायथः विच्छायथ विच्छायामि विच्छायावः विच्छायामः ततः अग्रे लिटि अनेकाच्त्वात् आमः अनुप्रयोगः भवति परन्तु आर्धधातुके परतः विकल्पेन अयम् आय इति भवति इत्यपि स्मर्तव्यम् अतः आमन्तात् कृभस्तीनाम् अनुप्रयोगः अपि स्मर्तव्यः अतः क्रियः अनुप्रयोगे विच्छायां चकार विच्छायां चक्रतुः विच्छायां चक्रुः विच्छायां चकर्थ विच्छायां चक्रतुः विच्छायां चक्र विच्छायां चकार विच्छायां चकर विच्छायां चक्रुः विच्छायां चक्रुम भुवः अनुप्रयोगे विच्छायां बभूव विच्छायां बभूवतुः विच्छायां बभूव विच्छायां बभूविथ विच्छायां बभूवत्थुः विच्छायां बभूव विच्छायां बभूव विच्छायां बभूविव विच्छायां बभूविम असः अनुप्रयोगे विच्छायामास विच्छायामासतुः विच्छायामासुः विच्छायामासिथ विच्छायामासथुः विच्छायामास विच्छायामास विच्छायामासिव विच्छायामासिम आर्धधातुके विकल्पेन आय इति भवति अतः पक्षे विविच्छ विविच्छतुः विविच्छुः सम्यक् ततश्च विविच्छित विविच्छतुः विविच्छ विविच्छ विविच्छिव विविच्छिम इत्यादीनि रूपाणि अपि ज्ञेयानि आम् अग्रे मूले एतावदेव उक्तमस्ति अस्तु इदानीं लुटिरूपाणि कथयामः आयपक्षे विच्छायिता विच्छायितारौ विच्छायितारः विच्छायितासि विच्छायितास्थः विच्छायितास्थ विच्छायितास्मि विच्छायितास्वः विच्छायितास्मः इडभावपक्षे विच्छिता विच्छितारौ विच्छितारः विच्छितासि विच्छितास्थः विच्छितास्थ विच्छितास्मि विच्छितास्वः विच्छितास्मः
अग्रे लृट् लकारोपि तत्रापि आर्धधातुः प्रदत्तं भवति अतः विकल्पेन आयपक्षे विच्छायिष्यति विच्छायिष्यतः विच्छायिष्यन्ति विच्छायिष्यसि विच्छायिष्यथः विच्छायिष्यथ विच्छायिष्यामि विच्छायिष्यावः विच्छायिष्यामः आयाभावपक्षे विच्छिष्यति विच्छिष्यतः विच्छिष्यन्ति विच्छिष्यसि विच्छिष्यथः विच्छिष्यथ विच्छिष्यामि विच्छिष्यावः विच्छिष्यामः लोटि तु आर्धधातुकपरकत्वं न लभ्यते इति कृत्वा विच्छायतु इति एवमेव रूपाणि विच्छाय नाम आय इति भवत्येव इति वा एवं खलु आम् विच्छायतु विच्छायतात् विच्छायतां विच्छायन्तु विच्छाय विच्छायतात् विच्छायतं विच्छायत विच्छायं विच्छायानि विच्छायाव विच्छायामः लुङि अविच्छायत् अविच्छायताम् अविच्छायन् अविच्छायः अविच्छायतम् अविच्छायत अविच्छायम् अविच्छायाव अविच्छायामः विधिलिङि विच्छायेत् विच्छायेतां विच्छायेयुः विच्छायेः विच्छायेतं विच्छायेत विच्छायेयं विच्छायेव विच्छायेम आशीलिङि आयः पक्षे विच्छाय्यात् विच्छाय्यास्तां विच्छाय्यासु विच्छाय्याः विच्छाय्यास्तं विच्छाय्यास्त विच्छाय्यासं विच्छाय्यास्व विच्छाय्यास्म आयाभावपक्षे विच्छात् विच्छास्तं विच्छासुः विच्छाः विच्छास्तं विच्छास्त विच्छासं विच्छास्व विच्छास्म लुङि तत्र तन्नाम आयस्य पक्षे अविच्छायीत् अविच्छायिष्टाम् अविच्छायिषुः अविच्छायीः अविच्छायिष्टम् अविच्छायिष्ट अविच्छायिषम् अविच्छायिष्व अविच्छायिष्म सम्यक् ततः आयाभावे अविच्छीत् अविच्छिष्टाम् अविच्छिषुः अविच्छीः अविच्छिष्टम् अविच्छिष्ट अविच्छिषम् अविच्छिष्व अविच्छिष्म लृङि अपि आयस्य पक्षे अविच्छायिष्यत् अविच्छायिष्यताम् अविच्छायिष्यन् अविच्छायिष्यः अविच्छायिष्यतम् अविच्छायिष्यत अविच्छायिष्यम् अविच्छायिष्व अविच्छायिष्व अविच्छायिष्म आयाभावपक्षे अविच्छिष्यत् अविच्छिष्यताम् अविच्छिष्यन् अविच्छिष्यः अविच्छिष्यतम् अविच्छिष्यत अविच्छिष्यम् अविच्छिष्याव अविच्छिष्याम इति इमानि रूपाणि भवन्ति अग्रे धातुः भवति मूले विषप्रवेशने प्रवेशनार्थे अयं धातुः भवति सेट् नैव तद् सकर्मकः विशति विशतः विशन्ति विशसि विशतः विशतः विशामि विशावः विशामः उपसर्गं योजयामः चेत् प्रविशति प्रविशतः प्रविशन्ति इत्यादीनि रूपाणि भवन्ति लोटि विवेश विविशतुः विविशुः विवेशिथ विविशथुः विविश विवेश विविशिव विविशिम लुटि वेष्टा वेष्टारो वेष्टारः वेष्टासि वेष्टास्थः वेष्टास्थ वेष्टास्मि वेष्टास्वः वेष्टास्मः लृटि वेक्षति वेक्षतः वेक्षन्ति वेक्षसि वेक्षथः वेक्षथः वेक्ष्यामि वेक्ष्यावः वेक्ष्यामः समीचीनं लोटि विशतु विशतात् विशतां विशन्तु विशतात् विशतं विशत विशानि विशाव विशाम लङि अविशत् अविशताम् अविशन् अविशः अविशतम् अविशत अविशम् अविशाव अविशाम विधिलिङि विशेत् विशेतां विषेयुः विषेः विषेतं विषेत विषेयं विषेव विषेम आशीलिङि विश्यात् विश्यास्तां विश्यासुः विश्याः विश्यास्तं विश्यास्त विश्यासं विश्यास्व विश्यास्म लुङि अविक्षत् अविक्षताम् अविक्षन् अविक्षः अविक्षतम् अविक्षत अविक्षम् अविक्षाव अविक्षाम विधिलिङि अवेक्षत् अवेक्षताम् अवेक्षन् अवेक्ष्यः अवेक्षतम् अवेक्ष्य अवेक्ष्यम् अवेक्ष्याव अवेक्ष्याम इति इमानि रूपाणि अत्र भवन्ति अग्रे धातुः वर्तते मृष आमर्शने आमर्शनं स्पर्शः अम्राक्षीत्
अमार्क्षीत् अमृक्षत् इति रूपत्रयम् उक्तं वर्तते। तदेव रमागमविकल्पद्वारा सिचः च विकल्पद्वारा इति भावः। एवं खलु तद् वार्तिकं पठितं खलु स्पृश मृष कृश त्रिविक्रमाञ्चिरेः सिज्वा वक्तव्यः तत्सर्वं लुङि समर्थव्यं सम्यक्। अस्तु लटि मृषति मृषतः मृषन्ति मृषसि मृषतः मृषतः मृषामि मृषावः मृषामः। लिटि ममर्ष ममृषतुः ममृषुः ममर्षिथ ममृषथुः ममृष ममर्ष ममृषिव ममृषिम। लुटि अनुदात्तस्य चतुर्थस्यान्यतरस्याम् इति विकल्पेन अमागमपक्षे तदेव नाम षत्वादिकं विधाय ष्टुत्वादिकं कृत्वा मृष्टा इति अमागमपक्षे रूपं मृष्टा मृष्टारो मृष्टारः मृष्टासि मृष्टास्थः मृष्टास्थ मृष्टास्मि मृष्टास्वः मृष्टास्मः। सम्यक्। ततः आमाभावपक्षे तु ऋकारस्य गुणे सति मर्ष्टा मर्ष्टारो मर्ष्टारः मर्ष्टासि मर्ष्टास्थः मर्ष्टास्थ मर्ष्टास्मि मर्ष्टास्वः मर्ष्टास्मः इति इमानि रूपाणि भवन्ति। लृटि अमः पक्षे मृक्षति मृक्षतः मृक्षन्ति मृक्षसि मृक्षथः मृक्षथ मृक्षयामि मृक्षावः मृक्षयामः। तदभावपक्षे मर्क्षति मर्क्षतः मर्क्षन्ति मर्क्षसि मर्क्षथः मर्क्षथ मर्क्ष्यामि मर्क्ष्यावः मर्क्ष्यामः। सम्यक्। लोटि मृषतु मृषतात् मृषतां मृषन्तु मृष मृषतात् मृषतं मृषत मृषानि मृषाव मृषामः। लङि अमृषत् अमृषताम् अमृषन् अमृषः अमृषतम् अमृषत अमृषम् अमृषाव अमृषामः। वितृङि मृषेत् मृषेतां मृषेयुः मृषेः मृषेतं मृषेत मृषेयं मृषेव मृषेम। आशीर्लिङि मृष्यात् मृष्यास्तां मृष्यासं मृष्याः मृष्यास्तं मृष्यास्त मृष्यासं मृष्यास्व मृष्यास्म। सम्यक्। तत्र लुङि त्रीणि रूपाणि मूलदत्तानि सन्ति खलु अम्राक्षीत् अमार्क्षीत् अमृक्षत्। तत्र अमः पक्षे एवं खलु अम्राक्षीत् अम्राष्टाम् अम्राक्षुः अम्राक्षिः अम्राष्टम् अम्राष्टा अम्राक्षम् अम्राक्षु अम्राक्ष्म। अमभावपक्षे अमार्क्षीत् अमार्ष्टाम् अमार्क्षुः अमार्ष्टिः अमार्ष्टम् अमार्ष्ट अमार्क्षम् अमार्क्षम् अमार्क्ष्व अमार्क्ष्म इति इमानि रूपाणि भवन्ति। लृङि तत्र अमृक्षत् नाम अमः पक्षे अमृक्षत् अमृक्षताम् अमृक्षन् अमृक्षः अमृक्षतम् अमृक्षत अमृक्षम् अमृक्ष्याव अमृक्ष्याम। अमभावपक्षे अमर्क्षत् अमर्क्षताम् अमर्क्ष्यन् अमर्क्ष्यः अमर्क्षतम् अमर्क्षत अमर्क्ष्यम् अमर्क्ष्याव अमर्क्ष्याम इति इमानि रूपाणि भवन्ति। सम्यक्। अस्तु। अग्रे उच्यते णुदप्रेरणे व्याख्याता कथयति णोपदेशोऽयं विषप्रवेशने इत्यारभ्य षद्लुयिषातने इत्यन्ताः अनिटः तत्र अदुपधस्य धरिभेट् अन्यस्य तु नित्यमेवेट् मृषेः अनुदात्तस्य चरदुसस्यान्यतरस्याम् इत्यं विकल्पः तदाह अम्राक्षीत् अमार्क्षीदिति स्पृशमर्षति सिज्वेति बहवः सिजभावे शलयुदाहतनिटः स इति मत्वा आह अमृक्षदिति णुदधातुणोपदेशः। अस्तु। अयं विषयः सर्वोऽपि अतीतः भवतु। अग्रे उच्यते ननु तनादिगणे एव अस्मिन् स्वरितेत्सु पठितस्य किमर्थम् इह पाठः इत्यत आह। तनादिगणे नाम प्रकृते तनादिगणस्तु नास्ति खलु तुदादिगणः अस्ति खलु। अस्तु पुनः एतां पङ्क्तिं पठामः। ननु तनादिगणे एव अस्मिन् स्वरितेत्सु पठितस्य किमर्थम् इह पाठः। तनादिगणे एव पठितस्य अस्मिन् गणे नाम तनादिगणे स्वरितेत्सु पठितस्य
अस्मिन् किमर्थम् इह पाठः इति वा अन्वयः पङ्क्तिः किञ्चित् न युज्यते किञ्चित् भाति यतोहि तनादिगणः नास्ति खलु अयं तु तुदादिगणः वर्तते अतः अत्र चिन्तनीयम् एवं खलु अन्यथा सङ्गतिः न भवति खलु तनादिगणे एव अस्मिन् स्वरितेत्सु पठितस्य किमर्थमिह पाठः इत्यतः तनादिगणे पठितः अयं तथापि अत्र पाठः कुतः इति वा वक्तव्यम् अत्र वाक्यस्य स्पष्टतायै किमाह कर्तृभिप्रायेऽपि इति मूले उक्तम् कर्तृभिप्रायेऽपि फले परस्मैपदार्थः पुनः पाठः पुनः अस्य पाठः एतदर्थः वर्तते इति भावः तुदादिगणे तद् तुदादि एव वक्तव्यं वस्तुतः तुदादिगणे पूर्वमयं पाठः अस्मिन्नेव गणे पूर्वम् अयं धातुः पठितः वर्तते तत्र अयं पाठः तत्र तदेव स्वरितेत्वात् उभयपदित्वमस्य भवति प्रकृते तु कर्तृकामक्रियाफले अपि परस्मैपदत्वमेव भवतु इत्येतदर्थमत्र पुनः पठितः वर्तते अयं धातुः रूपाणि तु समानानि एव भवन्ति इति भावः अस्तु अग्रे किं कथयति पश्यामः अस्तु न अग्रे तु षड्लुधातोः विषये चर्चा अस्ति भवतु तर्हि कथं रूपाणि तत्र अणोपदेशः चेत् नुदति नुदतः नुदन्ति नुदसि नुदथः नुदथ नुदामि नुदावः नुदामः एवं खलु तत्र च लिटि नुनोद नुनुदतुः नुनुदुः नुनोदिथ नुनुदतुः नुनुदथुः नुनुद नुनोद नुनुदिव नुनुदिम लुटि नोत्ता नोत्तारो नोत्तारः नोत्तासि नोत्तास्थः नोत्तास्थ नोत्तास्मि नोत्तास्वः नोत्तास्मः लोटि नुदतु नुदतात् नुदतान् नुदन्तु नुद नुदतात् नुदतन् नुदत नुदानि नुदाव नुदाम लङि अनुदत् अनुदताम् अनुदन् अनुदः अनुदतम् अनुदत अनुदम् अनुदाव अनुदाम इति लिङि नुदेत् नुदेतां नुदेयुः नुदेः नुदेतं नुदेत नुदेयं नुदेव नुदेम आशीलिङि नुद्यात् नुद्यास्तां नुद्यासुः नुद्याः नुद्यास्तं नुद्यास्त नुद्यासं नुद्यासु नुद्यास्म लङि अनौत्सीत अनौत्ताम् अनौत्सुः अनौत्सीः अनौत्तम् अनौत्त अनौत्सम् अनौत्स्व अनौत्स्म लृङि अनोत्स्यत् अनोत्स्यताम् अनोत्स्यन् अनोत्स्यः अनोत्स्यतम् अनोत्स्यत अनोत्स्यम् अनोत्स्याव अनोत्स्याम सम्यक् इति इमानि च रूपाणि अस्य धातोः भवन्ति सम्यक् ततः अग्रे कथयति षड्लुधातोर्भ्वादौ पठितादेवस्य सीदिति इत्यादिसिद्धेः इह पाठः व्यर्थित्यताः इह पाठ इति मूले उच्यते खलु षड्लुविशरणगत्यवसाधनेषु सीदति इत्यादि बहुवादिकवत् इह पाठो नुम्विकल्पार्थः सीदति सीदन्ति कथयति सीदन्ति इति शविकरणात् शत्रन्तात् ङीपि आच्छिनद्योर्निधि नुम्विकल्पार्थ इति पाठ इत्यर्थः स्त्रीलिङ्गे सीदन्ति इति तदर्थं नुम्विकल्पार्थम् अत्र एवं पाठः कृतः अस्ति इति भावः स्त्रीलिङ्गे सीदति सीदन्ति इति उभयथापि रूपं भवति इति भावः कथयति भ्वादावेव पाठे तु शप्निनोर्नित्यमिति नित्यो नुं स्यात् इति भावः तर्हि भ्वाद्यन्तर्गणे पाठे भ्वाद्यन्तर्गणे ज्वलादौ अस्य पाठो व्यर्थित्यताः ज्वलादौ इति मूले पश्यन्तु ज्वलादौ पाठस्तोणार्थः कथयति ज्वलितिसन्तेभ्यो णः इति कर्तरि णप्रत्ययस्य प्रत्ययार्थ इति भावः तदुदाहृत्य दर्शयति साधः साधः इति रूपम् अग्रे साधयिष्यते उभयत्र पाठस्य फलान्तरमाह स्वरार्थश्चेति मूले उक्तं खलु स्वरार्थश्च तदेव विशदति शबनुदात्तः अनुदात्तस्य सुप्पितौ इति पित्स्वरेण इति भावः शस्तूदात्तः मूले उक्तं खलु
प्रत्ययः आद्युदात्तश्च इत्यनेन इति भावः। एवं खलु इति विशेषः। एवं खलु। तर्हि अस्य अन्यानि रूपाणि कथयामः। तत्र सीदति सीदतः सीदन्ति सीदसि सीदथः सीदथः सीदामि सीदावः सीदामः। लिटि ससाद नाम एत्वाभ्यासरूपौ समर्थव्यौ। ससाद सेदतुः सेदुः सेदिथ सेदथुः सेद ससाद ससद सेदिव सेदिम। लुटि सत्ता सत्तारौ सत्तारः सत्ता सत्तास्थः सत्तास्थः सत्तास्मि सत्तास्वः सत्तास्मः। लृटि सत्स्य सत्यतः सत्यन्ति सत्स्यसि सत्यतः सत्यतः सत्स्यामि सत्स्यावः सत्स्यामः। एवं किल। लोटि सीदतु सीदतात् सीदतां सीदन्तु सीद सीदतात् सीदतं सीदत सीदानि सीदाव सीदामः। लङि असीदत् असीदताम् असीदन् असीदः असीदतम् असीदत असीदम् असीदाव असीदामः। इति सीदेत् सीदेतां सीदेयुः सीदेः सीदेतं सीदेत सीदेयं सीदेव सीदेम। आशिलिङि सद्यात् सद्यास्तां सद्यासुः सद्याः सद्यास्तं सद्यास्त सद्यासं सद्यास्व सद्यास्म। लुङि असदत् असदताम् असदम् असदः असदतम् असदत असदम् असदाव असदाम। लृङि असत्स्यत् असत्स्यताम् असत्स्यन् असत्स्यः असत्स्यतम् असत्स्यत असत्स्यम् असत्स्याम असत्स्याम इति इमानि रूपाणि भवन्ति। अग्रे शद्लुशातने इति धातुः वर्तते। कथयति ननु शद्लुशातने इत्यस्य भ्वादौ पाठादेव सिद्धे इह पाठो व्यर्थित्य आह स्वरार्थ एवेति इति। स्वरार्थ एव पुनः पाठः। कथयति प्रागुक् उक्तु पित्व अपित्व प्रकृतस्वरभेदार्थ एवेत्यर्थः। अस्तु। एवम् अग्रे कथयति ननु शत्रन्तादीपि उक्तरीत्या नुविकल्पार्थोऽपि कुतो न स्यादित्यताः शतातु नास्ति इति। मूलोक्तं शतातु नास्ति। शदेशितः इत्यात्मनेपदोक्तेः। अस्तु अग्रे व्याख्यातनं पश्यामः। शतेर्लटः शानदेव न तु शत्रादेश इत्यर्थः कुतित्यताः शदेशितः इति। शदेशितः इति आत्मनेपदोक्तेः इति तत्र कारणम्। शदेः शितः इति च पूर्वम् उक्तं वर्तते। भवतु नाम। इदानीम् अग्रे अग्रिमः धातुः अत्र द्रष्टव्यः वर्तते। मिलसङ्गमे इति कथयति व्याख्यातः। मूले तत्र अथ षट् स्वरितेतः इत्युच्यते। स्वरितेतः चेत् तर्हि उभयपदिनः इति खलु। आत्मनेपदी पदमपि भवति परस्मैपदमपि भवति एतेभ्यः धातुभ्यः। कथयति मिलसंश्लेषणे इति पठितस्य पुनः पाठः कर्तृभिप्राये तङर्थः। मिलति मिलते मिमेल मिमिले इत्यादीनि रूपाणि मूले दृश्यन्ते। अस्तु व्याख्यातः पठितस्य इति अस्मिन्नेव तुदादिगणे परस्मैपदेषु पठितस्य इत्यर्थः। तङर्थः इति पूर्वत्र पाठस्तु कर्तृभिप्राये परस्मैपदार्थ इति इत्यर्थः। एवं खलु। अस्तु तर्हि लटि मिलति मिलतः मिलन्ति मिलसि मिलतः किं किं मिल इति धातुरेव खलु पूर्वम्। अस्माभिः शद्ल इति धातोः रूपाणि उक्तानि वा न उक्तानि खलु। शद्ल इति धातोः रूपाणि नोक्तानि इति चिन्तयामि। अस्तु वदामः एकवारं। शीयते शीयेते शीयन्ते खलु। शीयसे शीयथे शीयध्वे शीये शीयावहे शीयामहे। लिटि शशाद शेदतुः शेदुः शेदिथ शेदथुः शेद शशाद शशद शेदिव शेदिम। शदेश्चितः इति स्मर्तव्यम्। अस्तु शत्ता शत्तारौ शत्तारः शत्तासि शत्तास्थः शत्तास्थ शत्तास्मि शत्तास्वः शत्तास्मः। लृटि शत्स्यति शत्स्यतः शत्स्यन्ति शत्स्यसि शत्स्यथः शत्स्यथः शत्स्यामि शत्स्यावः शत्स्यामः। लोटि शीयतां शीयेतां शीयन्तां शीयस्व शीयेथां शीयध्वं शीयै शीयावहि शीयामहि। लङि
अशीयत अशीयेताम् अशीयन्त अशीयथाः अशीयेथाम् अशीयध्वम् अशीये अशीयावहि अशीयामहि इति शीयेत शीयेयातां शीयेरन् शीयेथाः शीयेयाथां शीयेध्वं शीयेय शीयेवहि शीयेमहि आशिलिङि शद्यात् शद्यास्तान् शद्यासो शद्याः शद्यास्तन् शद्यास्त शद्यासन् शद्यास्तु शद्यास्म लुङि अशदत् अशदताम् अशदन् अशदः अशदतम् अशदत अशदम् अशदाव अशदाम विधिनि लृङि अशत्स्यत् अशत्स्यताम् अशत्स्यन् अशत्स्यः अशत्स्यतम् अशत्स्यत अशत्स्यम् अशत्स्याव अशत्स्यामस्तु बहुतु नाम अग्रिमः विषयः अस्माभिः पठितः एव नाम षट्स्वरितेतः मिलसङ्गमे मिलसंश्लेषणे इति पठितस्य पुनः पाठः कर्तृभिप्रायेतनर्थः मिलति मिलते मिमेल मिमिले इत्यादि रूपाणि च वक्तव्यानि सन्ति अधुना अस्तु मिलति मिलतः मिलन्ति मिलसि मिलतः मिलतः मिलामि मिलावः मिलामः आत्मनेपदे मिलते मिलेते मिलन्ते मिलसे मिलेथे मिलद्वे मिले मिलावहे मिलामहे लिटि अकर्मकश्च धातुः लिटि परस्मैपदे मिमेल मिमिलतुः मिमिलुः मिमेलिथ मिमिलथुः मिमिल मिमेल मिमिलिव मिमिलिम आत्मनेपदे मिमिले मिमिलाते मिमिलिरे मिमिलिषे मिमिलाथे मिमिलिद्वे मिमिले मिमिलिवहे मिमिलिमहे लुटि परस्मैपदे मेलिता मेलितारो मेलितारः मेलितासि मेलितास्तः मेलितास्थ मेलितास्मि मेलितास्वः मेलितास्मः आत्मनेपदे मेलिता मेलितारो मेलितारः मेलितासे मेलितासाथे मेलिताद्वे मेलिताहे मेलितास्वहे मेलितास्महे लृटि परस्मैपदे मेलिष्यति मेलिष्यतः मेलिष्यन्ति मेलिष्यसि मेलिष्यथः मेलिष्यथः मेलिष्यामि मेलिष्यावः मेलिष्यामः आत्मनेपदे मेलिष्यते मेलिष्येते मेलिष्यन्ते मेलिष्यसे मेलिष्येथे मेलिष्यद्वे मेलिष्ये मेलिष्यावहे मेलिष्यामहे लोटि परस्मैपदे मिलतु मिलतात् मिलतां मिलन्तु मिलतात् मिलतं मिलतमिलानि मिलाव मिलाम आत्मनेपदे मिलतां मिलेतां मिलन्तां मिलस्व मिलेधां मिलध्वं मिलै मिलावहै मिलामहै लङि परस्मैपदे अमिलत् अमिलताम् अमिलन् अमिलः अमिलतम् अमिलता अमिलतम् अमिलम् अमिलाव अमिलाम लङि आत्मनेपदे अमिलता अमिलेताम् अमिलन्त अमिलथाः अमिलेथाम् अमिलध्वम् अमिले अमिलावहि अमिलामहि विधिलिङि परस्मैपदे मिलेत् मिलेतां मिलेयुः मिलेः मिलेतं मिलेत मिलेयं मिलेव मिलेम आत्मनेपदे मिलेत मिलेयातां मिलेरन् मिलेथाः मिलेयाथां मिलेध्वं मिलेवय मिलेवहि मिलेमहि आशिलिङि परस्मैपदे मिल्यात् मिल्यास्तां मिल्यासो मिल्याः मिल्यास्तं मिल्यास्तमिल्यासं मिल्यास्व मिल्यास्म आत्मनेपदे मेलिशीष्ठ मेलिशीयास्तां मेलिशीरन् मेलिशीष्ठाः मेलिशीयास्तां मेलिशीध्वं मेलिशीय मेलिशीवहि मेलिशीमहि लुङि परस्मैपदे अमेलीत् अमेलिष्टाम् अमेलिषुः अमेलीः अमेलिष्टम् अमेलिष्ट अमेलिषम् अमेलिष्व अमेलिष्म आत्मनेपदे अमेलिष्ट अमेलिषाताम् अमेलिषत अमेलिष्ठाः अमेलिषाताम् अमेलिष्ठम् अमेलिषि अमेलिष्वहि अमेलिष्महि लृङि परस्मैपदे अमेलिष्यत् अमेलिष्यताम् अमेलिष्यन् अमेलिष्यः अमेलिष्यतम् अमेलिष्यत अमेलिष्यम् अमेलिष्याव अमेलिष्याम लृङि आत्मनेपदे अमेलिष्यत अमेलिष्येताम् अमेलिष्यन्त अमेलिष्यथाः अमेलिष्येथाम् अमेलिष्यध्वम् अमेलिष्ये अमेलिष्यावहे वहि अमेलिष्यामहि इति मिरधातुगतः विशेषः भवति अग्रे कः धातुः अस्ति इति अधुना पश्यामः मुच्लु मोक्षणे इति भवति अत्र आरम्भे एव कश्चन विशेषः उच्यते सूत्रमस्ति शेमुचादीनाम् इति शे इति सप्तम्यन्तं भवति मुचादीनाम् इति च षष्ठ्यन्तं भवति षष्ठीविभक्तेः बहुवचनान्तं भवति तत्र नुं स्यादिति शेषपूर्णमिति व्याख्याता कथयति इदितो नुं धातोः इत्यतस्तदनुवृत्तेरिति भावः नुं स्यात् नाम शे परतः मुचादीनां नुमागमः भवति मित्वात् तत्र मिदचोन्त्यात् परः इति परिभाषया अन्त्यात् अचः परः आगत्य अयं नुं तिष्ठति मुञ्चति मुञ्चति मुञ्चते इति पक्षद्वयस्य रूपं प्रदत्तं वर्तते तत्र लिटि लटि परस्मैपदे मुञ्चति मुञ्चतः मुञ्चन्ति मुञ्चसि मुञ्चथः मुञ्चथः मुञ्चामि मुञ्चावः मुञ्चामः ततः
आत्मनेपदे मुञ्चते मुञ्चेते मुञ्चन्ते मुञ्चसे मुञ्चेथे मुञ्चध्वे मुञ्चे मुञ्चावहे मुञ्चामहे। लिटि परस्मैपदे श परतः नास्ति अतः कृत्वा नुमः प्रसङ्गोऽपि नास्ति। अतः मुमोच मुमुचतुः मुमुचुः मुमोचितः मुमुचत्थुः मुमुच मुमोच मुमुचिव मुमुचिम। आत्मनेपदे मुमुचे मुमुचाते मुमुचिरे मुमुचे मुमुचिषे मुमुचाथे मुमुचिध्वे मुमुचे मुमुचिवहे मुमुचिमहे। लुटि मोक्ता इति एकं रूपं मूले प्रदत्तं वर्तते। मोक्ता मोक्तारौ मोक्तारः मोक्तासि मोक्तास्थः मोक्तास्थः मोक्तास्मि मोक्तास्मः मोक्तास्वः मोक्तास्मः इति परस्मैपदे। आत्मनेपदे मोक्ता मोक्तारौ मोक्तारः मोक्तासे मोक्तासाथे मोक्ताद्वे मोक्ताहे मोक्तास्वहे मोक्तास्महे। ततः लृटि परस्मैपदे मोक्ष्यति मोक्षतः मोक्ष्यन्ति मोक्ष्यसि मोक्षतः मोक्षतः मोक्ष्यामि मोक्षावः मोक्ष्यामः। आत्मनेपदे मोक्ष्यते मोक्ष्येते मोक्ष्यन्ते मोक्षसे मोक्ष्येथे मोक्षध्वे मोक्षे मोक्ष्यावहे मोक्ष्यामहे। लोटि परस्मैपदे मुञ्चतु मुञ्चतात् मुञ्चतां मुञ्चन्तो मुञ्च मुञ्चतात् मुञ्चतां मुञ्चतं मुञ्चता मुञ्चानि मुञ्चाव मुञ्चाम। लोटि आत्मनेपदे मुञ्चतां मुञ्चेतां मुञ्चन्तां मुञ्चस्व मुञ्चेतां मुञ्चध्वं मुञ्चै मुञ्चावहि मुञ्चामहि। लङि परस्मैपदे अमुञ्चत् अमुञ्चताम् अमुञ्चन् अमुञ्चः अमुञ्चतम् अमुञ्चत अमुञ्चम् अमुञ्चाव अमुञ्चाम। आत्मनेपदे अमुञ्चता अमुञ्चेताम् अमुञ्चन्ता अमुञ्चथाः अमुञ्चेताम् अमुञ्चध्वम् अमुञ्चे अमुञ्चावहि अमुञ्चामहि। विधिलिङि परस्मैपदे तत्र मुञ्चेत् मुञ्चेतां मुञ्चेयुः मुञ्चेः मुञ्चेतं मुञ्चेत मुञ्चेयं मुञ्चेव मुञ्चेम इति इमानि रूपाणि भवन्ति। ततः विधिलिङि आत्मनेपदे मुञ्चेत मुञ्चेयातां मुञ्चेरन् मुञ्चेथाः मुञ्चेयाथां मुञ्चेध्वं मुञ्चेय मुञ्चेवहि मुञ्चेमहि। आशीर्लिङः रूपद्वयं मूले दत्तमस्ति। मुच्यात् मुक्षीष्ट मुच्यात् इति परस्मैपदे भवति। मुच्यात् मुच्यास्तां मुच्यासुः मुच्याः मुच्यास्तं मुच्यास्ता मुच्यासं मुच्यास्व मुच्यास्म। आत्मनेपदे मुक्षीष्ट इति दत्तं। तत्र व्याख्याता कथयति लिङ्सिजावात्मनेपदेषु इति कित्वान् नौणिति भावः। अतः मुक्षीष्ट मुक्षीयास्तां मुक्षीरन् मुक्षीष्ठाः मुक्षीयास्थां मुक्षीध्वं मुक्षीय मुक्षीवहि मुक्षीमहि। लुङि परस्मैपदे अमुचत् इति रूपं दत्तमस्ति मूले। अमुचत् अमुचताम् अमुचन् तत्र व्याख्याता कथयति लुदित्वात् अङिति भावः। पुषाद्युदाद् लुदितः परस्मैपदेषु। अतः अमुचत् अमुचताम् अमुचन् अमुचः अमुचतम् अमुचत अमुचम् अमुचाव अमुचाम। तङः पक्षे अमुक्ता अमुक्षाताम् अमुक्षत व्याख्याता कथयति झलो झलिति सिजलोपिति भावः। तच्च पूर्वं पठितमेव अस्ति। सम्यक्। अतः अमुक्ता अमुक्षाताम् अमुक्षत आम् अमुक्ताः अमुक्षाताम् अमुग्ध्वम् अमुक्षि अमुक्ष्वहि अमुक्ष्महि इति इमानि रूपाणि भवन्ति। लृङि परस्मैपदे अमोक्षत् अमोक्षताम् अमोक्षन् अमोक्ष्यः अमोक्षतम् अमोक्षत अमोक्ष्यम् अमोक्ष्याव अमोक्ष्याम। आत्मनेपदे अमोक्षत अमोक्ष्येताम् अमोक्ष्यन्त अमोक्षथाः अमोक्ष्येताम् अमोक्ष्यध्वम् अमोक्ष्ये अमोक्ष्यावहि अमोक्ष्यामहि इति इमानि रूपाणि अत्र भवन्ति। समीचीनं। ततः अग्रे अग्रे धातुः दृश्यते।
लुप्लु छेदने लुप्लु इति धातुः वर्तते, छेदनार्थकः वर्तते। लुम्पते लुम्पति लुम्पते अलुपत् अलुप्ता इति कानिचन रूपाणि मूले दत्तानि सन्ति। वयं क्रमशः सर्वाणि वदामः। लटि परस्मैपदे लुम्पति लुम्पतः लुम्पन्ति, लुम्पसि लुम्पथः लुम्पथः, लुम्पामि लुम्पावः लुम्पामः। आत्मनेपदे लुम्पते लुम्पेते लुम्पन्ते, लुम्पसे लुम्पेथे लुम्पध्वे, लुम्पे लुम्पावहे लुम्पामहे। लिटि परस्मैपदे लुलोप लुलुपतुः लुलुपुः लुलोपितः लुलुपथुः लुलुप लुलोप लुलुपिव लुलुपिमः। लिटि आत्मनेपदे लुलुपे लुलुपाते लुलुपिरे लुलुपिषे लुलुपाथे लुलुपिध्वे, लुलुपे लुलुपिवहे लुलुपिमहे। लुटि परस्मैपदे लोप्ता लोप्तारो लोप्तारः लोप्तासि लोप्तास्थः लोप्तास्थ लोप्तास्मि लोप्तास्वः लोप्तास्मः। आत्मनेपदे लोप्ता लोप्तारो लोप्तारः लोप्तासे लोप्तासाथे लोप्ताध्वे लोप्ताहे लोप्तास्वहे लोप्तास्महे। लिटि परस्मैपदे लोप्स्यति लोप्स्यतः लोप्स्यन्ति लोप्स्यसि लोप्स्यतः लोप्स्यतः लोप्स्यामि लोप्स्यावः लोप्स्यामः। आत्मनेपदे लोप्स्यते लोप्स्येते लोप्स्यन्ते लोप्स्यसे लोप्स्येथे लोप्स्यध्वे लोप्स्ये लोप्स्यावहे लोप्स्यामहे। लोटि परस्मैपदे लुम्पतु लुम्पतातु लुम्पतां लुम्पन्तु लुम्प लुम्पतातु लुम्पतं लुम्पता लुम्पानि लुम्पाव लुम्पामः। लोटि आत्मनेपदे लुम्पतां लुम्पेतां लुम्पन्तां लुम्पस्व लुम्पेथां लुम्पध्वं लुम्पै लुम्पावहै लुम्पामहे। लङि परस्मैपदे अलुम्पत् अलुम्पताम् अलुम्पन् अलुम्पः अलुम्पतम् अलुम्पता अलुम्पम् अलुम्पाव अलुम्पामः। आत्मनेपदे अलुम्पता अलुम्पेताम् अलुम्पन्ता अलुम्पथाः अलुम्पेथाम् अलुम्पध्वम् अलुम्पे अलुम्पावहि अलुम्पामहि। विधिलिङि परस्मैपदे लुम्पेत लुम्पेतां लुम्पेयुः लुम्पेः लुम्पेतं लुम्पेता लुम्पेयं लुम्पेव लुम्पेमः। आत्मनेपदे लुम्पेत लुम्पेयातां लुम्पेरन् लुम्पेथाः लुम्पेयाथां लुम्पेध्वं लुम्पेय लुम्पेभि लुम्पेमहि। ततः आशीर्लिङि परस्मैपदे लुप्यात् लुप्यास्तां लुप्यासुः लुप्याः लुप्यास्तं लुप्यास्त लुप्यासं लुप्यास्व लुप्यास्म इति। आत्मनेपदे लुप्सीष्ट लुप्सीयास्तां लुप्सीरन् लुप्सीष्ठाः लुप्सीयास्तां लुप्सीध्वं लुप्सीय लुप्सीवहि लुप्सीमहि। लुङः रूपद्वयं मूले अस्ति अलुपत् अलुप अलुप्ता इति। परस्मैपदपक्षे अलुपत् अलुपताम् अलुपन् अलुपः अलुपदम् अलुपता अलुपम् अलुपाव अलुपामः। तदेव लिदित्वात् अङ् स्मर्तव्यः पुषाद्यङ् नैव लिदित्वात् लिदित्वात् अङ् न तु पुषाद्यङ्। अस्तु। आत्मनेपदे लुङि आत्मनेपदे अलुप्ता अलुप्साताम् अलुप्सता अलुप्ताः अलुप्साताम् अलुब्ध्वम् अलुप्सि अलुप्स्वहि अलुप्स्महि इति इमानि रूपाणि भवन्ति। ततः लृङि परस्मैपदे अलोप्स्यत् अलोप्स्यताम् अलोप्स्यन् अलोप्स्यः अलोप्स्यतम् अलोप्स्यत अलोप्स्यम् अलोप्स्याव अलोप्स्याम। आत्मनेपदे अलोप्स्यत अलोप्स्येताम् अलोप्स्यन्त अलोप्स्यताः अलोप्स्येथाम् अलोप्स्यध्वम् अलोप्स्ये अलोप्स्यावहि अलोप्स्यामहि इति इमानि भवन्ति रूपाणि। अग्रे मूले धातुं पश्यामश्चेत् विद्लुलाभे इत्यस्ति धातुः, एवं किल? तत्र विन्दति विन्दते विवेद विविदे इत्यादीनि रूपाणि सन्ति। अग्रे च उक्तं तत्र व्याघ्रभूत्यादिमते सेटकोऽयं वेदिता भाष्यमते अनिटकः वेत्ता परिवेत्ता परिर्वर्जने परिवेत्ता इत्यत्र ज्येष्ठं परित्यज्य दारान् अग्नीश्च लब्धवान् इत्यर्थः। परिवेत्ता इत्यस्य अर्थः नाम प्रयोगं सूचयन्नस्ति। तृन्तृचौ क्व
परिवेत्ता अत्र तृन्नन्तः तृजन्तः अपि अयं प्रयोगः सम्भवति कः परिवेत्ता इति व्याख्यात्रा तु अत्र नोक्तं किमपि ज्येष्ठं परित्यज्य इत्येव खलु स्यात् कस्तर्हि अभिप्रायः ज्येष्ठं परित्यज्य इति यदि तर्हि अत्र पाठभेदः द्रष्टव्यः अत्र किञ्चित् पाठः विकृतः अस्ति सत्यं ज्येष्ठं परित्यज्य इत्येव वर्तते आम् तर्हि प्रकृते तृञ्तृचौ इत्यपि खलु उक्तं तद् कुतः स्मार्यमाणं वर्तते इति स्वारस्यं ग्रन्थकारस्य चिन्तनीयम् तृण्णन्तत्वेन तृजन्तत्वेनापि परिवेत्ता इति रूपं सिद्ध्यति इति भावः परिवेत्ता इत्यस्य च अर्थः उक्तः ज्येष्ठं परित्यज्य दारान् अग्निश्च लब्धवान् सः परिवेत्ता इति परि उसरुपुरु वेतृ इत्यस्य तत्र अर्थः अयम् उक्तः वर्तते नाम तृन् अपि च तृच् इति प्रत्ययः तत्र भवति यदि विदधातौ तदापि एवम् अनिट्त्वेन प्रयोगः भवति इति भावः इति चिन्तयामि विशेषस्तु द्रष्टव्यः अस्तु तर्हि रूपाणि कथयामः लटि परस्मैपदे विन्दति विन्दतः विन्दन्ति विन्दसि विन्दथः विन्दथा विन्दामि विन्दावः विन्दामः आत्मनेपदे विन्दते विन्देते विन्दन्ते विन्दसे विन्दथे विन्दद्भे विन्दे विन्दावहे विन्दामहे लिटि परस्मैपदे विवेद विविधसुः विविदुः विवेदिथ विविधसुः विविध विवेद विविदिव विविदिम आत्मनेपदे विविदे विविदाते विविदिरे विविदिषे विविदाथे विविदिध्वे विविदे विविदिवहे विविदिमहे वेट्कत्वमस्य वर्तते नाम भाष्ये एवम् एकं मतं वर्तते भाष्यस्य व्याघ्रभूत्या सम्मते तु सेट्कः अयं भाष्ये तु अनिट्कत्वमेव अस्य वर्तते अतः अस्मदादीनां कृते उभयथापि अत्र प्रयोगः वक्तुम् उभयथापि अत्र प्रयोगः द्रष्टुं शक्यः वस्तुतः भाष्यमेव प्रमाणं तथापि मतान्तरे चेत् सेट्कत्वमपि भवति अस्तु भाष्यमतं पुरस्कृत्य आदौ वदामः अनिट्त्वपक्षे वेत्ता वेत्तारो वेत्तारः वेत्तासि वेत्तास्थः वेत्तास्थ वेत्तास्मि वेत्तास्वः वेत्तास्मः इटः पक्षे वेदिता वेदितारो वेदितारः वेदितासि वेदितास्थः वेदितास्थ वेदितास्मि वेदितास्वः वेदितास्मः ततः आत्मनेपदे वेत्ता वेत्तारो वेत्तारः वेत्तासे वेत्तासाथे वेत्ताद्वे वेत्ताहे वेत्तास्वहे वेत्तास्महे इटः पक्षे आत्मनेपदे वेदिता वेदितारो वेदितारः वेदितासे वेदितासाथे वेदिताद्वे वेदिताहे वेदितास्वहे वेदितास्महे ततः लृटि परस्मैपदे तत्र अनिट्कत्वपक्षे वेत्स्यति वेत्स्यतः वेत्स्यन्ति वेत्स्यसि वेत्स्यथः वेत्स्यथः वेत्स्यामि वेत्स्यावः वेत्स्यामः इटः पक्षे वेदिष्यति वेदिष्यतः वेदिष्यन्ति वेदिष्यसि वेदिष्यथः वेदिष्यथः वेदिष्यामि वेदिष्यावः वेदिष्यामः आत्मनेपदे अनिट्कत्वे सति वेत्स्यते वेत्स्येते वेत्स्यन्ते वेत्स्यते वेत्स्येते वेत्स्यद्वे वेत्स्ये वेत्स्यावहे वेत्स्यामहे इटः पक्षे वेदिष्यते वेदिष्येते वेदिष्यन्ते वेदिष्यसे वेदिष्येते वेदिष्यद्वे वेदिष्ये वेदिष्यावहे वेदिष्यामहे लोटि विदन्तो नैव विन्दतु विन्दतात् विन्दतां विन्दन्तु एवं खलु विन्द विन्दतात् विन्दतं विन्दतः विन्दानि विन्दाव विन्दामः लोटि आत्मनेपदे विन्दतां विन्देतां विन्दन्तां विन्दस्व विन्देतां विन्दत्वं विन्दयि विन्दावहि विन्दामहि परस्मैपदे लङि
अविन्दत् अविन्दताम् अविन्दन् अविन्दः अविन्दतम् अविन्दत अविन्दम् अविन्दाव अविन्दाम। आत्मनेपदे अविन्दत अविन्देताम् अविन्दन्त अविन्दथाः अविन्देताम् अविन्दध्वम् अविन्दे अविन्दावहि अविन्दामहि। विधिनिः परस्मैपदे विन्देत विन्देतां विन्देयुः विन्देः विन्देतं विन्देत विन्देयं विन्देव विन्देम। आत्मनेपदे विन्देत विन्देयातां विन्देरन् विन्देथाः विन्देयातां विन्देध्वं विन्देय विन्देवहि विन्देमहि। आशीर्लिङ्गि परस्मैपदे विद्यात् विद्यास्तां विद्यासु विद्याः विद्यास्तं विद्यास्तु विद्यासं विद्यास्व विद्यास्म। आत्मनेपदे वेदिशीष्ट वेदिशीयास्तां वेदिशीरन् वेदिशीष्ठाः वेदिशीयास्तां वेदिशीध्वं वेदिशीय वेदिशीवहि वेदिशीमहि। खलु अनिट् चेत् तर्हि तु वेदिष्ट वेदि वेत्सीयास्तां वेत्सीरन् वेत्सीष्ठाः वेत्सीयास्तां वेत्सीरन् वेत्सीय वेत्सीवहि वेत्सीमहि इत्येवं स्यात् किल। वेत्सीष्ट इति स्यात् प्रथमपुरुषस्य एकवचने च अस्तु। लुङि परस्मैपदे अविदत् अविदताम् अविदन् अविदः अविदतम् अविदत अविदम् अविदाव अविदाम। आत्मनेपदे अवेदिष्ट अवेदिषाताम् अवेदिषत अवेदिष्ठाः अवेदिषाथाम् अवेदिष्ठम् अवेदिषि अवेदिष्वहि अवेदिष्महि। लुङि परस्मैपदे अनिट्कत्वपक्षे अवेत्स्यत् अवेत्स्यताम् अवेत्स्यन् अवेत्स्यः अवेत्स्यतम् अवेत्स्यत अवेत्स्यम् अवेत्स्याव अवेत्स्याम। इडभावपक्षे परस्मैपदे नैव इटः पक्षे अनिट्कत्वेन उक्तानि इट्कत्वेन अधुना उच्यन्ते। अवेदिष्यत् अवेदिष्यताम् अवेदिष्यन् अवेदिष्यः अवेदिष्यतम् अवेदिष्यत अवेदिष्यम् अवेदिष्याव अवेदिष्याम। आत्मनेपदे अनिट्कत्वेन अवेत्स्यत अवेत्स्येताम् अवेत्स्यन्त अवेत्स्यथाः अवेत्स्येथाम् अवेत्स्यध्वम् अवेत्स्ये अवेत्स्यावहि अवेत्स्यामहि। आत्मनेपदपक्षे नैव आत्मनेपदपक्षः एव परन्तु इट्कत्वेन अवेदिष्यत अवेदिष्येताम् अवेदिष्यन्त अवेदिष्यथाः अवेदिष्येथाम् अवेदिष्यध्वम् अवेदिष्ये अवेदिष्यावहि अवेदिष्यामहि इति इमानि रूपाणि तत्र भवन्ति। सम्यक्। ततः अग्रिमः धातुः अत्र द्रष्टव्यः वर्तते। लिप उपदेः मूले कथयति उपदेहो वृद्धिः लिम्पति लिम्पते इति कथयति। तर्हि लट् लकारे लिम्पति लिम्पतः लिम्पन्ति लिम्पसि लिम्पथः लिम्पथ लिम्पामि लिम्पावः लिम्पामः। उपदेहः नाम वृद्धिः तद् बुद्धौ स्थापनीयम्। आत्मनेपदपक्षे उक्तानि खलु लिम्पते लिम्पेते लिम्पन्ते लिम्पसे लिम्पेते लिम्पद्वे लिम्पे लिम्पावहे लिम्पामहे। लिटि परस्मैपदे लिलेप लिलिपतुः लिलिपुः लिलेपिथ लिलिपथुः लिलिप लिलिप लिलेप लिलिपिव लिलिपिम। ततः आत्मनेपदपक्षे लिलिपे लिलिपाते लिलिपिरे लिलिपिषे लिलिपाथे लिलिपिध्वे लिलिपे लिलिपिवहे लिलिपिमहे। सम्यक् इति लिटिरूपाणि भवन्ति। लुटि मूलरूपाणि दत्तानि रूपमेकं दत्तं वर्तते। अन्येपि अत्र केचन विचाराः सन्ति। तांश्च विचारानादाय वयम् अग्रिमे पाठे अत्र पठिष्यामः। यतोहि सर्वाणि रूपाणि अत्र वक्तव्यानि इति चेत् समयः कश्चन अपेक्षितः भवति। अतः लुट आरभ्य रूपाणि उभयथा विना परस्मिन् पदे अपि आत्मनेपदे अपि अग्रिमे पाठे वयं वदिष्यामः। मङ्गलं सद्यः कुर्मः।
श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र तुदादिप्रकरणस्य अस्य नवमः एषः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।